इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। रक्षामन्त्रिणा राजनाथसिंहेन अद्य सञ्चेतितं यत् सरक्रीक क्षेत्रे पाकिस्तानस्य दुस्साहसं नैव सहिष्यते। सूचना प्रौद्योगिकी मन्त्री अश्विनी वैष्णवः प्रोक्तवान् यत् विद्युत् घटकीय विनिर्माण योजनायै 1.15 लक्षकोटिरूप्यात्मकाः निवेश प्रस्तावाः समायाताः। राष्ट्रिय स्वयं सेवक संघस्य सरसंघचालकः डॉक्टर मोहन भागवतः प्रोक्तवान् यत् स्वदेशी स्वावलम्बनयोः कोऽपि विकल्पः नैव भवितुमर्हति। अद्य देशः राष्ट्रपित्रे महात्मा गान्धिने लाल बहादुर शास्त्रिणे च श्रद्धाञ्जलिं समर्पयति। अपि च विजयादशम्याः पर्व अद्य सम्पूर्णे देशे महोल्लासेन समाचर्यते। अथ वार्ताः विशदीकृत्य। रक्षामन्त्रिणा राजनाथसिंहेन अद्य सञ्चेतितं यत् सरक्रीक क्षेत्रे पाकिस्तानस्य दुस्साहसं नैव सहिष्यते। सहैव एतस्य प्रत्युत्तररूपेण तावत् इतिहास भूगोलौ उभावपि परिवर्तिष्यते। श्रीसिंहेन भुजनगरे विजयादशम्याः अवसरे सेनाक्षमताभ्यासे भागः गृहीतः। अत्रावसरे सः शस्त्रपूजन समारोहेऽपि भागम् अभजत्। शस्त्रपूजनानन्तरं सैनिकान् सम्बोधयन् तेन प्रोदीरितं यत् सिन्दूराभियानावधौ पाकिस्तानदेशः लेहस्थलात् आरभ्य सरक्रीकपर्यन्तं भारतस्य रक्षाप्रणाल्याः भेदने असाफल्यम् अवाप्नोत्। प्रत्युत्तरे भारतीयसेनया पाकिस्तानस्य वायुरक्षाप्रणालीं प्रभज्य विश्वस्मिन् अयं सन्देशः प्रसारितः यत् भारतदेशः पाकिस्तानदेशस्य यदा कदापि महतीं क्षतिं कर्तुं शक्नोति। पाकिस्तान की नीयत साफ नहीं है। जिस तरह से हाल में पाकिस्तान की फौज ने सरक्रीक के सटे इलाकों में अपना मिलिट्री इंफ्रास्ट्रक्चर बढ़ाया है, वह उसकी नीयत बताता है। अगर सरक्रीक इलाके में पाकिस्तान की ओर से कोई भी हिमाकत की गई तो उसे ऐसा करारा जवाब मिलेगा कि इतिहास और भूगोल दोनों बदल जाएंगे। अवसरेऽस्मिन् रक्षामन्त्रिणा राजनाथसिंहेन सिन्दूराभियाने भूमिकाम् आविष्कृतवद्भ्यः सैनिकेभ्यः अपि सम्मानः प्रदत्तः। सूचना प्रौद्योगिकी मन्त्री अश्विनी वैष्णवः प्रोक्तवान् यत् विद्युत् घटकीय विनिर्माण योजनायै 1.15 लक्षकोटिरूप्यात्मकाः निवेश प्रस्तावाः समायाताः। नवदिल्ल्यां वार्ताहरान् विज्ञापयन् श्रीवैष्णवः प्रोक्तवान् यत् अस्याः योजनायाः अन्तर्गतम् आवेदनस्य अन्तिमतिथिः गतदिने समाप्ता। सहैव एतस्मिन् प्राप्तावेदनानां संख्या ऐतिहासिकी वर्तते। तेनोक्तं यत् विगतेषु 11 वर्षेषु सम्पादितः विश्वासः इदानीं निवेशवृत्तिसृजनोत्पादनेषु च परिवर्तते। राष्ट्रिय स्वयं सेवक संघस्य सरसंघचालकः डॉक्टर मोहन भागवतः अद्य नागपुरस्य रेशमबादस्थले विजयादशम्याः RSS इत्यस्य च शताब्दी वर्षसमारोहे जनान् सम्बोधितवान्। अत्रावसरे सः अवोचत् यत् आत्मनिर्भरतायाः वैश्विक एकतायाश्च समर्थकत्वेन अस्माभिः एतत् सुनिश्चेतव्यं यत् परावलम्बनम् अस्माकं दुर्बलता न भवेत्। वयं स्वेच्छया कार्यकरणे समर्थाः भवेम। तेन प्रोक्तं यत् स्वदेशी स्वावलम्बनयोः कोऽपि विकल्पः नैव भवितुमर्हति। सः एतदपि प्रख्यातवान् यत् अस्माभिः अन्ताराष्ट्रिय व्यापारिक सम्बन्धानामपि संरक्षणं विधातव्यम्। अवसरेऽस्मिन् पूर्वराष्ट्रपतिः रामनाथकोविन्दः मुख्यातिथित्वेन अस्मिन् कार्यक्रमे उपस्थितः आसीत्। श्रीभागवतः उक्तवान् यत् पहलगाम आक्रमणानन्तरम् अस्माभिः देशस्य दृढनेतृत्वं, सशस्त्रबलानां शौर्यं, समाजस्य दृढसंकल्पः, ऐक्यमनश्च अवलोकितः। अभी हाल में अमेरिका ने जो नई टैरिफ नीति अपनाई, उनके अपने हित के लिए अपनाई होगी, लेकिन उसकी मार तो सभी पर पड़ रही है। विश्व का जीवन परस्पर निर्भरता से ही चलता है। राष्ट्रों में आपस में सब प्रकार के संबंध होने पड़ते हैं। अकेला राष्ट्र अलगाव में, आइसोलेशन में जी नहीं सकता। परंतु ये निर्भरता मजबूरी में न बदल जाए तो स्वदेशी और स्वावलंबन का कोई पर्याय नहीं। हमको आत्मनिर्भर होना पड़ेगा, स्वदेशी का उपयोग करना पड़ेगा। संस्कृतवार्तायाः संस्करणमिदम्
इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR इति चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। अद्य देशः राष्ट्रपितुः महात्मा गान्धिनः 55अधिकैकशततमायाः जयन्त्यवसरे तस्मै श्रद्धाञ्जलिं समर्पयति। अवसरेऽस्मिन् न केवलं भारते अपितु विदेशेष्वपि विविधाः कार्यक्रमाः आयोज्यन्ते। अस्मिन् अवसरे राष्ट्रियराजधान्याः राजघाटक्षेत्रे गान्धिनः समाधिस्थले सर्वधर्मप्रार्थना सभायाः आयोजनं विहितम्। तत्र तावत् राष्ट्रपति द्रौपदी मुर्मुः, उपराष्ट्रपतिः सीपी राधाकृष्णन्, प्रधानमन्त्री नरेन्द्र मोदी, लोकसभाध्यक्षः ओम बिरला, आवास नगरीय प्रकरणानां मन्त्री मनोहर लाल इत्येते महात्मा गान्धिने पुष्पाञ्जलिं समर्पितवन्तः। विपक्षदलस्य नेता राहुल गान्धी राष्ट्रपित्रे महात्मा गान्धिने श्रद्धाञ्जलिं समर्पितवान्। असौ एकस्मिन् अन्तर्जालीय पटलसन्देशमाध्यमेन प्रोक्तवान् यत् महात्मा गान्धिना सत्य अहिंसा सद्भावानां सिद्धान्तमाध्यमेन देशः एकत्रीकृतः। अनेन सर्वेपि शान्ति सत्यतादिषु सन्मार्गेषु गन्तुं प्रेरिताः भविष्यन्ति। देशः अद्य भूतपूर्वप्रधानमन्त्रिणः लालबहादुरशास्त्रिणः 61अधिकैकशततमायाः जयन्त्यवसरे तमपि सश्रद्धं स्मरति। उपराष्ट्रपतिः सीपी राधाकृष्णन् अद्य पूर्वप्रधानमन्त्रिणे लालबहादुरशास्त्रिणे श्रद्धाञ्जलिं समर्पितवान्। सममेव प्रोक्तवान् यत् शास्त्रिणः जीवनं नेतृत्वं च सत्यतायाः, नैतिकतायाः, साहसस्य च उदाहरणम् अस्ति। एतत् तावत् युवकानां राष्ट्रस्य हिताय च प्रेरणादायकं भविष्यति। अस्मिन् अवसरे श्रीमोदी प्रोक्तवान् यत् लाल बहादुर शास्त्री एकः असाधारण राजनेता आसीत्। तस्य विनम्रस्वभावेन, दृढसङ्कल्पेन च असामान्यसमयेऽपि देशः सुदृढो सञ्जातः। प्रधानमन्त्रिणा नरेन्द्रमोदिना शास्त्रीयगायकस्य छन्नुलाल मिश्रस्य निधनमाश्रित्य शोकः प्रकटितः। गायकस्य अद्य प्रभाते 89तमे वयसि मिर्जापुरे निधनम् अभवत्। सः तावत् बहुभ्यः मासेभ्यः अस्वस्थः आसीत्। सामाजिकसञ्जालीय सन्देशे श्रीमोदिना प्रोक्तं यत् तेन जीवनपर्यन्तं भारतीयकलायाः, संस्कृतेश्च संवर्धनाय कार्यं कृतम्। महात्मा गान्धिनः जयन्त्यवसरे गृहमन्त्री अमितशाह अद्य नवदिल्लीस्थे खादी ग्रामोद्योग भवने GST इति वस्तु सेवाकर बचत महोत्सवे खादी ग्रामोद्योग उत्पादनम् आधृत्य राष्ट्रव्यापिनः न्यूनकर विक्रयापणस्य शुभारम्भं कृतवान्। अद्यारभ्य नवम्बर मासस्य 5 दिनाङ्कं यावत् खादी ग्रामोद्योग मेलके जनेभ्यः खादी परिधानेषु 20% परिमितस्य शुल्कमुक्तिः भविष्यति। तथा च खादी ग्रामोद्योग उत्पादकेषु 10% परिमितस्य शुल्कमुक्तिः भविष्यति। विजयादशम्याः पर्व अद्य सम्पूर्णे देशे महोल्लासेन आचर्यते। अयं दिवसः नवरात्रिपर्वणः समाप्तेः प्रतीकः अस्ति। अयं महोत्सवः भगवतः रामस्य विजयाय आचर्यते। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः राजधान्याः नवदिल्ल्याः रक्तदुर्गस्य माधवदास उद्याने आयोजिते दशहरा उत्सवे भागग्रहणं करिष्यति। अपरत्र प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रियराजधान्याः IP एक्सटेंशन क्षेत्रे रामलीला समिति द्वारा आयोजिते दशहरा उत्सवे भागं भजिष्यति। राष्ट्रपति द्रौपदी मुर्मुः, प्रधानमन्त्री नरेन्द्र मोदी च विजयादशमी पर्वमाधृत्य देशवासिभ्यः स्वकीयाः शुभकामनां प्रदत्तवन्तौ इति वार्ताः।